ओं नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डं त्रयोविंशः सर्गः। अंगदाभिवादनं। ततः समुपजिग्रन्ति कपिराजस्य तन्मुखं पतिं लोकश्रुतातारा मृतं वचनमब्रवीन्। शेषे त्वं विषमे दुःखम् अनुक्त्वा वचनं मम उपलोपचिते वीर सुदुःखे वसुधातले। मत्तप्रियतरा नूनं वानरेन्द्रमही तव शेषे हितां परिष्वज्य मां च न प्रतिभाषसे। सुग्रीवस्य वशं प्राप्तः विदिरेश भवद्यहो सुग्रीव एव विक्रान्तः वीरसाहसिकप्रिय। वृक्षवानरमुख्यास्त्वां बलिनः पर्युपासते येषां विलपितं कृच्छ्रम् अंगदस्य च शोचतः। मम चेमां गिरं श्रुत्वा किं त्वं न प्रतिबुध्यसे। इदं तद्वीरशयनं यत्र शेषे हतो युधि शायिता निहता यत्र त्वयैव रिपवः पुरा। विशुद्धसत्त्वाभिजन प्रिययुद्ध मम प्रिय। मामनाथां विहायैकां गतस्त्वमसि मानद शूरायन प्रदातव्यां कन्या खलु विपच्चितां। शूरभार्यां हतां पश्य सद्यो मां विधवां कृताम् अवभग्नच्च मे मानः भग्ना मे शाश्वती गतिः। अगाधे च निमग्नास्मि विपुले शोकसागरे अश्मसारमयं नूनम् इदं मे हृदयं दृढं। भर्तारं निहतं दृष्ट्वा यन्नाद्य शतदा गतं सुकृच्चैव हि भर्ता च प्रकृत्या मम च प्रियः। आहवे च पराक्रान्तः शूरः पञ्चत्वमागतः पतिहीना तु या नारी कामं भवतु पुत्रिणी। धनधान्यैः सुपूर्णापि विधवेद्युच्यते जनैः। स्वगात्रप्रभवे वीर शेषे रुधिरकर्दमे कृमिरागपरिस्तोमे त्वम् आत्मशयने यथा। रेणुशोणितसंवीतं गात्रं तव समन्ततः परिरब्धुं न शक्नोमि भुजाभ्यां प्लवगर्षभ। कृतकृत्योऽत्य सुग्रीवः वैरेऽस्मिन्नतिदारुणे यस्य रामविमुक्तेन कृतमेकेषुना भयं। शरेण हृदि लग्नेन गात्रसंस्पर्शने तव भार्यामि त्वां निरीक्षन्ति त्वयि पञ्चत्वमागते। उद्बबर्गशरं नीलः तस्य गात्रगदं तथा गिरिगह्वरसंलीनं दीप्तमाशीविषं यथा। तस्य निष्कृष्यमानस्य बाणस्य च बभौ द्युतिः अस्तमस्तः समृद्धः रश्मिर्दिनकरादिव। पेदुक्षदज्जदारास्तु व्रणेभ्यस्तस्य सर्वशः ताम्रकैरिकसम्पृक्ताः दारा इव धराधरात् अवकीर्णं विमार्जन्ति भर्तारं रणरेणुना। अस्रैर्नयनजैशूरं शिशेश्चास्त्रसमाहतं रुधिरोक्षितसर्वाङ्गं दृष्ट्वा विनिहतं पतिम् उवाच तारा पिङ्गाक्षं पुत्रमङ्गदमङ्गना। अवस्थां पश्चिमां पश्य पितुः पुत्रः सुदारुणां। सम्प्रसक्तस्य वैरस्य गदोऽन्तपापकर्मणा बालसूर्योज्ज्वलतनुं प्रयान्तं यमसाधनम्। अभिवादय राजानं पितरं पुत्रमानदम् एवमुक्तसमुत्थाय जग्राहचरणौ पितुः भुजाभ्यां पीनवृत्ताभ्याम् अंगदोऽहमिति ब्रुवन्। अभिवादयमानं त्वाम् अंगदं त्वं यथा पुरा दीर्घायुर्भव पुत्रेति किमर्थं नाभिभाषसे।
अहं पुत्रसहाया त्वाम् उपासे गदचेतनं सिंहेन निहतं सद्यः गौसवत्सेव गोवृषम् इष्ट्वा सङ्ग्रामयज्ञेन रामप्रहरणाम्बसीम् अस्मिन्नवभृदे स्नातः कथं पत्न्या मया विना या दत्ता देवराजेन तव तुष्टेन संयुगे शादकुम्भमयी मालां तां ते पश्यामि नेह किं राजश्रीर्न जहाति त्वां गदासुमपि मानद शूर्यस्यावर्तमानस्य शैलराजमिव प्रभां न मे वचपत्यमिदं त्वया कृतं न चास्मि शक्ता विनिवारणे तव हता स पुत्रास्मि हतेन संयुगे सह त्वया श्रीर्विजहाति मामिह। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे अंगदाभिवादनं नाम त्रयोविंशः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।